श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 18-तमः सर्गः। लोकापवादभयात् रामपरुषोक्तिः। तां तु पार्श्वस्थितां प्रह्वां रामः सम्प्रेक्ष्य मैथिलीं हृदयान्तर्गतक्रोधः व्याहर्तुम् उपचक्रमे। येषासि निर्जिता भद्रे शत्रुं जित्वा मया रणे पौरुषाद्यदनुष्ठेयं तदेतदुपपादितम्। गतोऽस्म्यन्तम् अमर्षस्य धर्षणा सम्प्रमार्जिता अवमानश्च शत्रुश्च मया युगपदुद्धृतौ। अद्य मे पौरुषं दृष्टम् अद्य मे सफलः श्रमः अद्य तीर्णप्रतिज्ञत्वात् प्रभवामीह चात्मनः। या त्वं विरहिता नीता चलचित्तेन रक्षसा दैवसम्पादितो दोषः मानुषेण मया जितः। सम्प्राप्तम् अवमानं यः तेजसा न प्रमार्जति कस्तस्य पुरुषार्थोऽस्ति पुरुषस्याल्पतेजसः। लङ्घनं च समुद्रस्य लङ्कायाश्चावमर्दनं सफलं तस्य तत्श्लाघ्यं महत्कर्म हनूमतः। युद्धे विक्रमतश्चैव हितं मन्त्रयतश्च मे सुग्रीवस्य ससैन्यस्य सफलोऽद्य परिश्रमः। निर्गुणं भ्रातरं त्यक्त्वा यो मां स्वयमुपस्थितः विभीषणस्य भक्तस्य सफलोऽद्य परिश्रमः। इत्येवं ब्रुवतस्तस्य सीता रामस्य तद्वचः मृगीवोत्फुल्लनयना बभूवाश्रुपरिप्लुता। पश्यतस्तां तु रामस्य भूयः क्रोधो व्यवर्धता प्रभूताज्यावसिक्तस्य पावकस्येव दीप्यतः। स बद्ध्वा भ्रुकुटीं वक्त्रे तिर्यक्प्रेक्षितलोचनः अब्रवीत् परुषं सीतां मध्ये वानररक्षसाम्। यत् कर्तव्यं मनुष्येण धर्षणां परिमार्जता तत् कृतं सकलं सीते शत्रुहस्तादमर्षणात्। निर्जिता जीवलोकस्य तपसा भावितात्मना अगस्त्येन दुराधर्षा मुनिना दक्षिणेव दिक्। विदितश्चास्तु ते भद्रे योऽयं रणपरिश्रमः सतीर्णः सुहृदां वीर्यात् न त्वदर्थं मया कृतः। रक्षता तु मया वृत्तम् अपवादं च सर्वशः प्रख्यातस्यात्मवंशस्य न्यङ्गं च परिरक्षता। प्राप्तचारित्रसन्देहा मम प्रतिमुखे स्थिता दीपो नेत्रातुरस्येव प्रतिकूलासि मे दृढम्।
तद्गच्छ ह्यभ्यनुज्ञाता यथेष्टं जनकात्मजे एतादश दिशो भद्रे कार्यमस्ति न मे त्वया। कः पुमान् हि कुले जातः स्त्रियं परगृहोषितां तेजस्वी पुनरादद्यात् सुहृल्लेख्येन चेतसा। रावणाङ्कपरिभ्रष्टां दृष्टां दुष्टेन चक्षुषा कथं त्वां पुनरादद्यां कुलं व्यपदिशन् महत्। तदर्थं निर्जिता मे त्वं यशः प्रत्याहृतं मया नास्ति मे त्वय्यभिष्वङ्गः यथेष्टं गम्यतामितः। इति प्रव्याहृतं भद्रे मयैतत् कृतबुद्धिना लक्ष्मणे भरते वा त्वं कुरु बुद्धिं यथा सुखम्। सुग्रीवे वानरेन्द्रे वा राक्षसेन्द्रे विभीषणे निवेशय मनः सीते यथा वा सुखमात्मनः। न हि त्वां रावणो दृष्ट्वा दिव्यरूपां मनोरमां मर्षयेत चिरं सीते स्वगृहे परिवर्तिनीम्। ततः प्रियार्हश्रवणा तदप्रियम् प्रियादुपसृत्य चिरस्य मैथिली मुमोच बाष्पं सुभृशं प्रवेपिता गजेन्द्रहस्ताभिहते वसल्लकी। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 18शततमः सर्गः।